గోవింద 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 హరి గోవింద గోవింద హరి గోవింద. शचीभिरिति शचीभिः देवैवेव देवो देवैव सविता सवितेव देवो देवैव सविता इव सविता सवितेवेव सविता सत्यधर्मा सत्यधर्मा सवितेवेव सविता सत्यधर्मा सविता सत्यधर्मा सत्यधर्मा सविता सविता सत्यधर्मेन्द्र इन्द्रः सत्यधर्मा सविता सविता सत्यधर्मेन्द्रः सत्यधर्मेन्द्र इन्द्रः सत्यधर्मा सत्यधर्मेन्द्रो नरेन्द्रः सत्यधर्मा सत्यधर्मेन्द्रो न सत्यधर्मेति सत्यधर्मा इन्द्रो ननेन्द्र इन्द्रो नतस्थौ तस्थौ नेन्द्र इन्द्रो नतस्थौ नतस्थौ तस्थौ ननतस्थौ समरे समरे तस्थौ ननतस्थौ समरे तस्थौ समरे समरे तस्थौ तस्थौ समरे पथीनां पथीनागो समरे तस्थौ तस्थौ समरे पथीनां समरे पथीनां पथीनागो समरे समरे पथीनां समर इति सं अरे पथीनामिति पथीनां संवरत्रा वरत्रा सगो संवरत्रा दधातन दधातन वरत्रा सगो संवरत्रा दधातन वरत्रा दधातन दधातन वरत्रा वरत्रा दधातन निर्निर्दधातन वरत्रा वरत्रा दधातन निः दधातन निर्निर्दधातन दधातन निराहावानाहावान् निर्दधातन दधातन निराहावान् निराहावानाहावान् निर्निराहावान् कृणोतन कृणोतनाहावान् निर्निराहावान् कृणोतन आहावान् कृणोतन कृणोतनाहावानाहावान् कृणोतन आहावानित्याहावान् कृणोतनेति कृणोतन सिञ्चामः अभटमभटगो सिञ्चामहै सिञ्चामः अभटमुद्रिणमुद्रिणमभटकं सिञ्चामहै सिञ्चामः अभटमुद्रिणम् अभटमुद्रिणमुद्रिणमभटमभटमुद्रिणं भयं भयमुद्रिणमभटमभटमुद्रिणं भयम् उद्रिणं भयं भयमुद्रिणमुद्रिणं भयं विश्वा विश्वा भयमुद्रिणमुद्रिणं भयं विश्वा भयं विश्वा विश्वा भयं भयं विश्वाहा विश्वा भयं भयं विश्वाहा विश्वाहा विश्वा विश्वाहा दस्तमदस्तमः विश्वा विश्वाहा दस्तम् अहादस्तमदस्तमः हादस्तमक्षितमक्षितमदस्तमः हादस्तमक्षितम् अदस्तमक्षितमक्षितमदस्तमदस्तमक्षितम् अक्षितमित्यक्षितम्
निष्कृताः मम वटमवटन् निष्कृताः वन्निष्कृताः मम वटगोषु वरत्रमवटन् निष्कृताः वन्निष्कृताः मम वटगोषु वरत्रम् निष्कृताः ममिति निष्कृता आहवम् अवटगोषु वरत्रमवटमवटगोषु वरत्रगोषु शेचनगोषु वरत्रमवटमवटगोषु वरत्रगोषु शेचनम् सुवरत्रगोषु वरत्रगोषु शेचनम् सुवरत्रमिति सुवरत्रम् सुषेचनमिति सुसेचनम् उद्रिणगो सिञ्चे सिञ्च उद्रिणमुद्रिणगो सिञ्चे अक्षितमक्षितगो सिञ्च उद्रिणमुद्रिणगो सिञ्चे अक्षितम् सिञ्चे अक्षितमक्षितगो सिञ्चे सिञ्चे अक्षितम् अक्षितमित्यक्षितम् सीरा युञ्जन्ति युञ्जन्ति सीरा सीरा युञ्जन्ति कवयः कवयो युञ्जन्ति सीरा सीरा युञ्जन्ति कवयः युञ्जन्ति कवयः कवयो युञ्जन्ति युञ्जन्ति कवयो युगा युगा कवयो युञ्जन्ति युञ्जन्ति कवयो युगा कवयो युगा युगा कवयः कवयो युगाविवि युगा कवयः कवयो युगावि युगावि युगा युगावि तन्वते तन्वते वियुगा युगावि तन्वते वितन्वते तन्वते विवितन्वते पृथक् पृथक् तन्वते विवितन्वते पृथक् तन्वते पृथक् पृथक् तन्वते तन्वते पृथक् पृथगिति पृथक् धीरा देवेषु देवेषु धीरा धीरा देवेषु सुम्नया सुम्नया देवेषु धीरा धीरा देवेषु सुम्नया देवेषु सुम्नया सुम्नया देवेषु देवेषु सुम्नया सुम्नयेति सुम्नया युनक्त सीरा सीरा युनक्त युनक्त सीरा विवि सीरा युनक्त युनक्त सीरा वि सीरा विवि सीरा सीरा वियुगा युगा वि सीरा सीरा वियुगा वियुगा युगा वियुगा तनोत तनोत युगा वियुगा तनोत युगा तनोत तनोत युगा युगा तनोत कृते कृते तनोत युगा युगा तनोत कृते तनोत कृते कृते तनोत तनोत कृते यो नौ कृते तनोत तनोत कृते यो नौ कृते यो नौ कृते कृते यो नौ वपत वपत यो नौ कृते कृते यो नौ वपत यो नौ वपत वपत यो नौ वपदेः वपत यो नौ वपदेः वपदेः वपत वपदेः बीजम् बीजमिह वपत वपदेः बीजम् इह बीजम् बीजमिहेह बीजम् बीजम् साङ्ग्रहण्येष्यायजते इमान् जनतागो सङ्गृह्णानीति द्वादशारत्नीरशना भवति द्वादशमासाः संवत्सरः संवत्सरमेवावरुन्धे मौञ्जे भवति ऊर्ध्वै मुञ्जाः ऊर्जमेवावरुन्धे चित्रा नक्षत्रम् भवति चित्रम् वा एतत् कर्म यदश्वमेधः समृद्ध्यै पुण्यनामदेव यजनमध्यवस्यति पुण्यामेव तेन कीर्तिमभिजयति अपदाति ऋत्विजः समावहञ्जा सुब्रह्मण्याय सुवर्गस्य लोकस्य समष्ट्यै केशश्मश्रुमपते नखानि निकृन्तते दतो धावते स्नाति आहतं वासः परिधत्ते पाप्मनोपहत्यै वाचै यत्वोपवसति सुवर्गस्य लोकस्य गुप्त्यै रात्रिञ्जागरयन्त आसते सुवर्गस्य लोकस्य समष्ट्यै विविमे त्वापयस्पतिम् देवानां धेनुगो सुदुघावनपस्फुरन्ति
ఇంద్రः సోమం పిబతు క్షేమో అస్తు నః శ్రీవైకుంఠ విరక్తాయ స్వామి పుష్కరిణీ తటే రమయా రమమాణాయ వెంకటేశాయ మంగళం. ఎదుటనున్నాడు వీడే ఈ బాలుడు, ఎదుటనున్నాడు వీడే ఈ బాలుడు, ఎదుటనున్నాడు వీడే ఈ బాలుడు, ఎదుటనున్నాడు వీడే ఈ బాలుడు, మది తెలియ తెలిపి శ్రీ
ఈతడు అందరికాధారమైన ఆది పురుషుడీతడు విందై మున్నారగించి విదురుని కడనీతడు అందరికాధారమైన ఆది పురుషుడీతడు ఆది పురుషుడీతడు ఆది పురుషుడీతడు సనకాదులు కొనియాడెడి సర్వాత్మకుడీతడు వనజ భవాదులకును దైవమైన తడీతడు సనకాదులు కొనియాడెడి సర్వాత్మకుడీతడు వనజ భవాదులకును దైవమైన తడీతడు ఇన మండలమున చలగే హిత వైభవుడీతడు మును పుట్టిన దేవతలకు మూలభూతీతడు అందరికాధారమైన ఆది పురుషుడీతడు సిరులో సగియ శోధ ఇంట శిశువైన తడీతడు ధరనాముల మందలలో తగచరించెనీతడు సిరులో సగియ శోధ ఇంట శిశువైన తడీతడు ధరనాముల మందలలో తగచరించెనీతడు సరసతలను కొల్లెతలకు జనముల సగెనీతడు సరసతలను కొల్లెతలకు జనముల సగెనీతడు
ದೀನ ರಕ್ಷಕ ತಿರುಪತಿಯ ವೆಂಕಟರಮಣ ನಾನೇನ ಮಾಡಿದೆನೋ ರಂಗಯ್ಯ ರಂಗ ನೀಯನ್ನ ಕಾಯಬೇಕು ನೀಯನ್ನ ಕಾಯಬೇಕು. ಅಖಗಳ ಕಳೆದು ಅಮೋಘ ದೇವನ್ನ ಭಕುತರ ಕಾವನ್ನ ಎನ್ನಯ ಜೀವನ್ನ ಜಗತ್ಪತಿಯ ತೋರಮ್ಮ ಎನಗೆ ಕರುಣವ ಮಾಡಮ್ಮ. ಅಖಗಳ ಕಳೆದು ಅಮೋಘ ದೇವನ್ನ ಭಕುತರ ಕಾವನ್ನ ಎನ್ನಯ ಜೀವನ್ನ ಜಗತ್ಪತಿಯ ತೋರಮ್ಮ ಎನಗೆ ಕರುಣವ ಮಾಡಮ್ಮ. ಮೃಗಲಾಂಛನ ವದನೆ ಮೃದು ಸರಸಿ ಜಾಸದನೆ ಮೃಗಲಾಂಛನ ವದನೆ ಮೃದು ಸರಸಿ ಜಾಸದನೆ ಹಗಲು ಇರಳು ನಿನ್ನ ಸಂಯೋಗನ್ನ ಅನಂತ ಭೋಗನ್ನ ಕಿರೀಟಿಯ ಬೀಗನ್ನ ಜಗತ್ಪತಿಯ ತೋರಮ್ಮ ಎನಗೆ ಕರುಣವ ಮಾಡಮ್ಮ. ಜಗತ್ಪತಿಯ ತೋರಮ್ಮ ಎನಗೆ ಕರುಣವ ಮಾಡಮ್ಮ. ಭ್ರಮರ ಕುಂತಲ ಜಾಣೆ ಸುಮಲ ಕೋಕಿಲ ಗಾನೆ ಭ್ರಮರ ಕುಂತಲ ಜಾಣೆ ಸುಮಲ ಕೋಕಿಲ ಗಾನೆ ಕಮಲ ತುಳಸಿ ಮಣಿಹಾರನ್ನ ಜಗದೋದ್ಧಾರನ್ನ ದಶಾವತಾರನ್ನ ಜಗತ್ಪತಿಯ ತೋರಮ್ಮ ಎನಗೆ ಕರುಣವ ಮಾಡಮ್ಮ. ಜಗತ್ಪತಿಯ ತೋರಮ್ಮ ಎನಗೆ ಕರುಣವ ಮಾಡಮ್ಮ. ಅಜರಾಮನನ ಸಿದ್ಧಿ